अथ षष्ठतमः सर्गः। भृशमाव्रजमानस्य तस्याथो वामलोचनं प्रस्फुरश्चास्कलद्रामो वेपदुश्चास्य जायते उपलक्ष्य निमित्तानि सुशुभानि मुहुर्मुहुः अपि क्षेमं नु सीताया इति वै व्याजकार च त्वरमाणो जगामाथ सीता दर्शनलालसः सूर्यमावसतं दृष्ट्वा बभूवोद्विग्नमानसः उद्भ्रमन्निव वेगेन विक्षिपन् रघुनन्दनः तत्र तत्रोटजस्थानमभिवीक्ष्य समन्ततः ददर्श पर्णशालां च रहितां सीतया तदा श्रिया विरहितां ध्वस्तां हेमन्ते पद्मिनीमिव रुदन्तमिव वृक्षैश्च म्लानपुष्पमृगद्विजं श्रिया विहीनं विध्वस्तं संत्यक्तवनदेवतं विप्रकीटाजिनकुशं विप्रविद्धभृसीकटं दृष्ट्वा शून्यं निजस्थानं विललाप पुनः पुनः कृता मृता वा नष्टा वा भक्षिता वा भविष्यति विलीनाप्यथवा भीरुरथवा मनमाश्रिता गता विजेतुं पुष्पाणि फलान्यपि च वा पुनः अथवा पद्मिनीं याता जलार्धं वा नदीं गता यत्नान् मृगयमाणस्तु न ससादवनि प्रियां शोकरक्तीक्षणः शोकादुन्मत्त इव लक्ष्यते वृक्षाद् वृक्षं प्रधावन् स गिरेरत्रिं नरान्नदीं बभूव विलपन् रामश्चोकार्णवपरिप्लुतः अपि काचित् त्वया दृष्टा सा कदम्बप्रिया प्रिया कदम्ब यदि जानीषे संससीतां सुभाननां स्निग्धपल्लवसङ्कासां पीतकौसेयवासिनीं संसस्व यदि वा दृष्टां बिल्वोपमस्तनी अथवा अर्जुनसंसत्वं प्रियां तामर्जुनप्रियां जनकस्य सुतां भीरुर्यदि जीवति वा न वा ककुभः ककुभोरुं तां व्यक्तं जानाति मैथिलीं यथा पल्लवपुष्पाढ्यो भाति ह्येष वनस्पतिः भ्रमरैरुपगीतश्च यथा द्रुमवरोह्ययं येष व्यक्तं विजानाति तिलकस्तिलकप्रियाम् अशोकशोकापनुदशोकोपहतचेतसं त्वन्नामानं कुरु क्षिप्रं प्रिया सन्दर्शनेन मां यदि तालत्वया दृष्टा पक्वतालफलस्तनी कथयस्व वरारोहां कारुण्यं यदि ते मयि यदि दृष्टा त्वया सीता जम्बुजम्बूफलोपमां प्रियां यदि विजानीषे निस्सङ्खं कथयस्व मे अहो त्वं कर्णिकाराध्य सुपुष्पैः शोभसे भृशं कर्णिकारप्रिया साध्वी संसदृष्टा प्रिया यदि च्यूतनीपमहासालान् पनसान् कुरवान्धवान् दाडिमानसमाननसान् गत्वा दृष्ट्वा रामो महायशाः मल्लिका माधवीश्चैव चम्पकान् केतकीस्तदा पृच्छन् रामो वनेभान्तक उन्मत्त इव लक्ष्यते अथवा मृगशाभाक्षिं मृगजानासि मैथिलीं मृगविप्रेक्षणी कान्ता मृगीभिः सहिता भवेतु गजसा गजनासोरुर्यदि दृष्टा त्वया भवेतु तां मन्ये विदितां तुभ्यमाख्याहि वरवारणी सातूल यदि सा दृष्टा प्रिया चन्द्र निभानना मैथिली मम विस्रब्धं कथयस्व न ते भयम् किं तावसि प्रिये
दूरे दुष्टासि कमले क्षणे वृक्षैराश्चाद्यचात्मानं किं मां न प्रतिभाससे तिष्ठ तिष्ठ वरारोगी न तेस्ति करुणामयी नात्यर्थं हास्यशीलासि किमर्थं मामुपेक्षसे पीतकौसेयकेनासि सूचिता वरवर्णिनी ध्यावन्त्यपि मया दृष्टा तिष्ठयत्यस्ति सौहृदम् नैव सा नूनमथवा हिंसिता चारुहासिनी कृच्छ्रप्राप्तं न मां नूनं यथोपेक्षितुमर्हति व्यक्तं सा भक्षिता बाला राक्षसैः पिसितासनैः विभज्याङ्गानि सर्वाणि मया विरहिता प्रिया नूनं तच्छुभदन्तोष्टं सुनासं चारुकुण्डलं पूर्णचन्द्रनिभं ग्रस्तं मुखं निष्प्रभतां गतं सा हि चम्पकवर्णाभा ग्रीवाग्रैवेयशोभिता कोमला विलपन्त्यास्तु कान्ताया भक्षिता शुभा नूनं विक्षिप्यमाणौ तौ बाहुपल्लवकोमलौ भक्षितौ वीपमानाग्रं सहस्ताभरणाङ्गदौ मया विरहिता बाला रक्षसां भक्षणाय वै सातेनेव परित्यक्ता भक्षिता बहुबान्धवा हा लक्ष्मणमहाबाहो पश्यसि त्वं प्रियां क्वचित् हा प्रिये क्व गता भद्रे हा सीतेति पुनः पुनः इत्येवं विलपन् रामः परिधावन् वनाद्वनं क्वचिदुद्भ्रमति वेगात् क्वचित् विभ्रमति बलात् क्वचिन्मत्त इवाभाति कान्तान्वेषणतत्परः स वनानि नदीशैलान् गिरिप्रस्रवणानि च काननानि च वेगेन भ्रमत्य परिसंस्थितः तथा स गत्वा विपुलं महाध्वनं परीत्य सर्वं त्वतमैथिलीं प्रति अनिष्टिता स चकारमार्गणे पुनः प्रियाया परमं परिश्रमम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये अरण्यकाण्डे 6तमः सर्गः।